राष्ट्रपति पदासीना द्रौपदी मुर्मु अद्य त्रिदिनात्मिकीं यात्राम् उद्दिश्य बिहारराज्यं गमिष्यति। बिहार प्रशासन पक्षतः सज्जितं चतुर्थं कृषिक्षेत्रगतं प्रारूपं लोकार्पयिष्यति। अन्येषु कार्यक्रमेषु अपि भवेत् राष्ट्रपतेः सहभागिता। नैर्वाचनिक राज्येषु तीव्रीभूताः गतिविधयः। भाजपेति दलाध्यक्षः जेपी नड्डा अद्य कोटा अजमेर संभागयोः कार्यकर्तृभिः समं रणनीति निर्माणे कुर्यात् संवादम्। राहुल प्रियंका गान्धिनोः अद्य प्रारभते तेलंगाना राज्ये निर्वाचन प्रचारम्। अद्य सेनाधीक्षकाणां सम्मेलने उपस्थितः स्यात् रक्षामन्त्री राजनाथ सिंहः। गतात् दिनद्वयात् सेनायाः परिचालनसज्जतानां समीक्षाः समेत्य वर्तमानकाले उदीयमानेषु सुरक्षापरिदृश्येषु जायमानः विचारः। संयुक्त राज्य अमेरिकीय राष्ट्रपतेः इस्राएल यात्रायाः पूर्वं गजा चिकित्सालये आक्रमणम्। 500 जनानां मृत्युः। इस्राएल गजायाः संघटनेन एकेन परस्परं स्थापितः आक्रमणारोपः। संयुक्त राज्य अमेरिका संयुक्त राष्ट्रेण च कथितम् आक्रमणान्वीक्षणं भविष्यति। जो बाइडेन इत्येतस्य वक्तव्ये रूस राष्ट्रपतेः प्रतिक्रिया। पुतिन इत्येषः उक्तवान् परेषां सम्मानम् अवगच्छतु। अद्य चीन देशीयं स्वीय समकक्षं शी जिनपिंग इत्यमुं मेलिष्यति पुतिन इत्येषः। विदेशमन्त्रिणः डॉक्टर एस जयशंकरस्य वियतनाम यात्रायाः अद्य अन्तिमं दिनम्। गतदिने भारतीय समुदायं सम्बोधयन् उक्तवान् भवतां प्रयासैः द्वयोः देशयोः मध्ये ऐतिहासिक सांस्कृतिक सम्बन्धं सुदृढं जायमानम्। अपि च क्रिकेट विश्व चषक स्पर्धायाम् अद्य चेन्नई प्राङ्गणे अफगानिस्तान न्यूजीलैंड मध्ये भवेत् क्रीडा। गतदिने क्रीडिते द्वन्द्वे नीदरलैंड्स दलेन दक्षिणाफ्रीका दलं 38 धावनाङ्कैः पराभूतम् आसीत्। अभिवादये, अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे अथ वार्ताः। राष्ट्रपतिपदासीना द्रौपदी मुर्मु अद्य त्रिदिनात्मिकीं यात्राम् उद्दिश्य बिहारराज्यं गमिष्यति। पटनानगरे राष्ट्रपतिः अद्य 20-23-28 वर्षेभ्यः बिहारस्य चतुर्थं कृषिक्षेत्रगतं प्रारूपं लोकार्पयिष्यति। तत्रैव श्वः राष्ट्रपतिः मोतीहारी-स्थले महात्मगान्धी केन्द्रीय विश्वविद्यालयस्य प्रथमे दीक्षान्तसमारोहे सम्मिलिता भविष्यति। सममेव पटना राजभवने पीवीटीजी इत्येतस्य सदस्यैः समं संवादं समाचरिष्यति। राष्ट्रपतिः गुरुवासरे सायं पटनानगरे स्थितस्य अखिल भारतीय आयुर्विज्ञान संस्थानस्य एम्स इत्येतस्य प्रथमे दीक्षान्तसमारोहे अपि उपस्थास्यति। बिहारयात्रायाः अन्तिमे दिने राष्ट्रपतिः द्रौपदी मुर्मुः दक्षिणबिहारस्य केन्द्रीय विश्वविद्यालयस्य तृतीये दीक्षान्तसमारोहे सहभागितां समाचरिष्यति। भारतीय जनता पार्टी दलस्य अध्यक्षः जगत प्रकाश नड्डा अद्य राजस्थाने कोटा अजमेर जनपदयोः यात्रां करिष्यति। जेपी नड्डा तत्र कोटा जनपदस्य लोटस अनन्ता इत्येतस्मिन् औद्योगिकक्षेत्रे विभिन्नेषु कार्यक्रमेषु सहभागितां करिष्यति। कार्यक्रमे जनान् सम्मिल्य सः सायं अजमेर जनपदस्य किशनगढ़ स्थाने मार्बल एसोसिएशन इत्यस्य जनान् मिलित्वा विभिन्नेषु विषयेषु चर्चां करिष्यति। एतदनन्तरं सः विविधेषु संघटनात्मकेषु उपवेशनेषु अपि सहभागं करिष्यति। अवधातव्यं यत् इतः पूर्वं जेपी नड्डा सोमवासरे एव राजस्थानयात्रां कृतवान् आसीत्। तदा जोधपुरे दलनेतृभिः सह पदाधिकारिभिः च सह उपवेशनानि कृतवान् आसीत्। राजस्थान विधानसभा निर्वाचनम् आलक्ष्य कांग्रेस दलम् अद्य राजधान्यां नवदिल्ल्याम् उपवेशनं समाचरिष्यति। आगामि विधानसभा निर्वाचनाय प्रत्याशिनां चयने विचारार्थं कांग्रेस केन्द्रीय निर्वाचन समितेः सम्मेलनं स्यात्। अत्र 100 आसनेषु सर्वसम्मतनामसु निर्णयः भवेत्। इतः पूर्वं मंगलवासरे कांग्रेस दलस्य स्क्रीनिंग कमिटी इति परीक्षण समितेः मन्त्रणा समाचरिता आसीत्।
ध्येयं यत् राजस्थाने नवंबर मासस्य 25 दिनाङ्के विधानसभा निर्वाचनं भविष्यति, अतः कांग्रेस दलं पुनरपि सत्ता प्रापणार्थं यथावश्यकं पदक्षेपान् समाचरति। रक्षामन्त्री राजनाथ सिंहः अद्य नवदिल्ल्यां सेनाधीक्षकाणां सम्मेलने सहभागितां समाचरेत्। अत्रावसरे रक्षासेनाप्रमुखः जनरल अनिल चौहानः, सेनाप्रमुखः जनरल मनोज पाण्डेयः, वायुसेनाप्रमुखः एयर चीफ मार्शल वी.आर. चौधरी सम्मेलनं सम्बोधयेयुः। अत्रान्तरे भारतप्रशासनस्य प्रधानवैज्ञानिकपरामर्शदः डॉक्टर अजय कुमार सूदः अपि राष्ट्रियसुरक्षायै प्रौद्योगिक्याः लाभप्रापणविषये एकं सम्भाषणं प्रकाशयेत्। अक्टोबर मासस्य 16 दिनाङ्के समारब्धम् एतत् सेनाधीक्षकाणां सम्मेलनं अक्टोबर मासस्य 20 दिनाङ्कं यावत् प्रचलिष्यति। एषः शीर्षस्तरीयः द्विवार्षिककार्यक्रमः वैचारिकाधारे विचारार्थं भारतीयसेनायै महत्त्वपूर्णेभ्यः नीतिगतनिर्णयेभ्यः सुविधाप्रदानपरकसंस्थागतमञ्चत्वेन अस्ति। अधुना अल्पविरामः अनन्तरं पुनः मिलामः अत्रैव डीडी न्यूज़ वाहिन्यामेव। थिंक IIT, थिंक विद्या मंदिर, थिंक IIT, थिंक विद्या मंदिर, थिंक IIT, थिंक विद्या मंदिर। मैं क्या जी सब जानते हैं, जहां दिखे मारियो, अपना समझ के खा लियो। तुम्हें पता है इन्वेस्टर्स के लिए एक इन्वेस्टर प्रोटेक्शन फंड होता है IPF, लेकिन अगर तुम्हारा ट्रेड एक्सचेंज पर एग्जीक्यूट नहीं हुआ या फिर कोई गारंटीड रिटर्न्स वाली स्कीम है तो ये IPF आपकी मदद नहीं कर सकता है। और अगर आपका ब्रोकर ही डिफॉल्टर बन जाए तो फिर IPF आपको कॉम्पेंसेशन दिला सकता है। कहां से सीखा? NSE की साइट पर। सोचकर समझकर इन्वेस्ट कर। विरामस्य अनन्तरं पुनरपि भवतां स्वागतम्। विदेशमन्त्रिणः डॉक्टर एस जयशंकरस्य वियतनाम यात्रायाः अद्य अन्तिमं दिनम् अस्ति। विशिष्टयात्रायाम् एतस्यां विदेशमन्त्री गतदिने भारतीयं समुदायं सम्बोधयन् उक्तवान् यत् अत्र निवसन्तः भवन्तः भारतवासिनः उभयोः देशयोः मिथः ऐतिहासिकान् सांस्कृतिकान् च सम्बन्धान् दृढान् कुर्वन्तः सन्ति, येन कारणेन देशौ विकासपथे अग्रेसरौ स्तः। एतस्मिन्नेव कार्यक्रमे सः उक्तवान् यत् G20 इति सम्मेलनमाध्यमेन वैश्विकमञ्चे भारतस्य प्रतिष्ठा लोके अभवत् इति। India and Vietnam have had such strong relations over such a long period. And today I can say that chemistry between us as people, as countries, that chemistry is also today supported by what is happening in the world. That when we look at the state of the world, it is actually today a very volatile world, very uncertain. Lot of things are very difficult in many parts of the world. And this part of the world is not without its own challenges. But again, those challenges have actually only strengthened our commitment and our resolve to do more things together. केन्द्रीयः विदेशराज्यमन्त्री वी मुरलीधरन् इत्येषः ओमान राजधानीं मस्कट इत्यत्र प्राप्तवान्। सः तत्र ओमान प्रशासनेन सह द्विपक्षीयहितसम्बद्धेषु विभिन्नेषु प्रकरणेषु चर्चां करिष्यति। जनसञ्चारमाध्यमेषु एकस्मिन् सन्देशे सः लिखितवान् यत् सः ओमान नेतृत्वेन सह सार्थकचर्चायै अथ विविधभारतीयसमुदायेन सह मेलितुं प्रतीक्षां कुरुते इति। संयुक्तराज्यामेरिकीय राष्ट्रपतेः इस्राएल यात्रायाः पूर्वं गजा चिकित्सालये वायवीयम् आक्रमणं दुरापादितं, येन तत्र 500 जनानां मृत्युः अभवत्। इस्राएल फिलिस्तीन देशयोः संघटनेन एकेन परस्परम् आक्रमणारोपः स्थापितः अस्ति, परम् इस्राएल देशस्य प्रधानमन्त्री बेंजामिन नेतन्याहू एतत् आक्रमणं निराकृतवान्। संयुक्तराष्ट्र मानवाधिकार प्रमुखः गाजा चिकित्सालये विहितस्य आक्रमणस्य निन्दा कृता। अथ उक्तवान् यत् गाजा पट्टी इत्यत्र आक्रमणं सर्वथा अस्वीकार्यमस्ति। यः कोऽपि एतत् सर्वं कारितवान् तस्मै एतस्य उत्तरम् अवश्यं दातव्यं भविष्यति।
गजा इत्यत्र विहिते चिकित्सालयाक्रमणे संयुक्तराज्यामेरिकायाः राष्ट्रपतिः जो बाइडेन् इत्येषः दुःखं प्रकटितवान्। बाइडेन् इत्येषः जनसञ्चारमाध्यमेषु एक्स पटले लिखितवान् यत् सः गजा इत्यत्र विहिते अल् अहली अरब इति चिकित्सालये विस्फोटकारणेन लोकानां महती क्षतिः अभवत्। तेन अहम् अत्यन्तं दुःखितः अस्मि। सः लिखितवान् यत् एतं समाचारं श्रुत्वा एव अहं जॉर्डन इत्यस्य राज्ञा अब्दुल्ला द्वितीयेन इस्राएल प्रधानमन्त्रिणा नेतन्याहु इत्यनेन सह वार्तां कृतवान्। अथ स्वीयं राष्ट्रियसुरक्षादलम् अपि विषयं ज्ञातुं निर्दिष्टवान्। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः गतदिने नवदिल्लीस्थिते विज्ञानभवने 69तम राष्ट्रियचलच्चित्रपुरस्कारान् प्रदत्तवती। एतस्मिन् वर्षे फीचर फिल्म इति श्रेण्यां 31, नॉन फीचर फिल्म इति चलच्चित्रश्रेण्यां च 24 पुरस्काराः प्रदत्तं गताः। समारोहे प्रसिद्धाभिनेत्री वहीदा रहमानः दादा साहेब फाल्के इति सम्मानेन सम्मानितं गता। आर माधवन इत्यनेन निर्देशिताय रॉकेट्री द नाम्बी इफेक्ट इत्येतस्मै चलच्चित्राय सर्वोत्कृष्टः चलच्चित्रपुरस्कारः प्रदत्तं गतः। राष्ट्रियैकताविषये निर्मितं कश्मीर फाइल्स इत्येतत् चलच्चित्रं श्रेष्ठचलच्चित्रस्य नर्गिस दत्तपुरस्कारः जितवत्। तावत् RRR इति चलच्चित्रं मनोरञ्जनावहं श्रेष्ठं लोकप्रियं चलच्चित्रपुरस्कारं प्राप्तवत्। अल्लू अर्जुनः पुष्पा द राइज पार्ट 1 इत्येतस्मै चलच्चित्राय श्रेष्ठाभिनेतुः पुरस्कारं प्राप्तवान्। तत्रैव श्रेष्ठाभिनेत्री पुरस्कारः आलिया भट्टः कृति सैननः च क्रमेण गंगूबाई काठियावाड़ी मिमीथी चलच्चित्रयोः कृति संयुक्तरूपेण प्राप्तवत्यौ। पुरस्कारक्रमे पंकजः त्रिपाठी श्रेष्ठसहायकाभिनेतुः पुरस्कारम् आप्तवान्। पल्लवी जोशी च श्रेष्ठसहायकाभिनेत्रीत्वेन पुरस्कृतं गता। एतद् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् शुभं भूयात्।